ଆପଣ ଯଦି ସମସ୍ତ କାର୍ଯ୍ୟରେ ବିଜୟୀ ହେବା ପାଇଁ ଚାହୁଁଥାନ୍ତି, ସମସ୍ତ କାର୍ଯ୍ୟରେ ସଫଳତା ଚାହୁଁଥାନ୍ତି, ତେବେ ନିଶ୍ଚୟ ଏ ମନ୍ତ୍ରଟିକୁ ପ୍ରୟୋଗ କରନ୍ତୁ ଏବଂ ରେଜଲ୍ଟ ଦେଖନ୍ତୁ। ପ୍ରଥମେ ଏହି ମନ୍ତ୍ରଟିକୁ ସ୍ମରଣ କରିବା ପୂର୍ବରୁ ପ୍ରତିଦିନ ସକାଳେ ଓ ସନ୍ଧ୍ୟାରେ ସ୍ନାନ ସାରି ନିରାମିଷ ଭୋଜନ କରି 108 ଥର ଜପ କଲେ ସକଳ କାର୍ଯ୍ୟରେ ବିଜୟ ଲାଭ ହୋଇଥାଏ। ଏହା ବହୁ ପରୀକ୍ଷିତ ମନ୍ତ୍ରଟିଏ। ଆପଣ ଯଦି ସମସ୍ତ କାର୍ଯ୍ୟରେ ବିଜୟୀ ହେବା ପାଇଁ ଚାହୁଁଥାନ୍ତି, ସମସ୍ତ କାର୍ଯ୍ୟରେ ସଫଳତା ଚାହୁଁଥାନ୍ତି, ତେବେ ନିଶ୍ଚୟ ବାରାଣାସୀ ପଶ୍ଚିମ ଭାଗେ ଭୀମଚଣ୍ଡୀ ମହାସତୀ ତସ୍ୟ ସ୍ମରଣ ମାତ୍ରେଣ ସର୍ବଦା ବିଜୟୀ ଭବେତ୍। ବାରାଣାସୀ ପଶ୍ଚିମ ଭାଗେ भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे
भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मारणमात्रेण सर्वदा विजयी भवेत्।
वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमुहासति तस्य स्मरणमात्रेण
सर्वदा विजयी भवेत्। वाराणस्यां पश्चिमभागे भीमचण्डीमहा